श्रीरामपञ्चरत्नस्तोत्रं कञ्जातपत्राय तलोचनाय कर्णावतं सोज्ज्वलकुण्डलाय कारुण्यपात्राय शुभंशजाय नमोऽस्तु रामाय च लक्ष्मणाय विद्युन्निवाम्बोधसुविग्रहाय विद्याधरैः संस्तुतसद्गुणाय वीरावतारय विरोधिहर्त्रे नमोस्तु रामाय च लक्ष्मणाय संसक्तदिव्यायुधकार्मुकाय समुद्रगर्वापहरायुधाय सुग्रीवमित्राय सुरारिहन्त्रे नमोस्तु रामाय च लक्ष्मणाय पीताम्बरालङ्कृताय मध्यकाय पीतामहेन्द्रामरवन्दिताय पित्रे सभक्तस्य जनस्य मात्रे नमोस्तु रामाय च लक्ष्मणाय नमो नमस्ते नमस्तेऽखिलपूजिताय नमो नमस्तेन्दुनिभाननाय नमो नमस्ते रघुवंशजाय नमोऽस्तु रामाय च लक्ष्मणाय इमानि पञ्चरत्नानि त्रिसन्त्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इति श्रीशङ्कराचार्यविरचित श्रीरामपञ्चरत्नस्तोत्रं सम्पूर्णम्